महिषासुरवधः ध्यानम् ओम् उद्यद्भानुसहस्रकान्तिमरुण क्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसत् वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच निगण्यमानम् तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरकोपाद्ययो योद्धुमथाम्बिकाम् स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य चित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारम् चैव वाजिनाम् चिच्छेद च धनुः सद्यो ध्वजम् चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुगैः सच्छिन्न धन्वा विरतो हताश्वो हतसारथिः अभ्यधावत ताम् देवीम् खड्ग चर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णदारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यति वेगवान् तस्या खड्गो भुजम् प्राप्य पफाल नृपनन्दन ततो जग्राह शूलम् स कोपादरुण लोचनः शिक्षेप च ततस्तत्तु भद्रकाल्याम् महासुरः जाज्वल्यमानम् तेजोभिरविबिम्बमिवम्बरात् दृष्ट्वा तदा पतच्छूलम् देवी शूलममुञ्चत तच्छूलम् शतधातेन नीतम् स च महासुरः हते तस्मिन्महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिम् मुमोचाथ देव्यास्तामम्बिका द्रुतम् हुङ्काराभिहताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलम् बाणैस्ततपि साच्छिनत् ततः सिंहः समुत्पत्त्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीम् गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्त्य निपत्य च मृगारिणा करप्रहारेण शिरः चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् भाष्कलम् बिन्दिपालेन बाणैस्ताम्रम् तथान्तकम् उग्रास्यमुग्रवीर्यम् च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि नाकायात् पातयामास वैशिरः दुर्धरम् दुर्मुखम् चोभौ शरैनिन्येयमक्षयम् एवम् संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण क्षुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्याम् च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावतसोऽसुरः सिंहम् हन्तुम् महादेव्या कोपम् चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्याम् पर्वतानुच्चाञ्चिक्षेप च ननाद च वेगभ्रमण विक्षुण्णा महीतस्य व्यवशीर्यत लाङ्गूलेनाहतश्चाब्दिप्लावयामास सर्वतः धुतशृङ्गविभिन्नाश्च खण्डम् खण्डम् ययुर्घनाः श्वासानिलास्ता शतशो निपेतुर्नभसोऽचलाः इति क्रोधसमाध्मातम् आपतन्तम् महासुरम् दृष्ट्वा सा चण्डिका कोपम् तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशम् तम् बबन्ध महासुरम् तत्याजमाहिषम् रूपम् सोऽपि बद्धो महामृधे
ततः सिंहो भवत् सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यते। तत एवाशु पुरुषम् देवी चिच्छेदसायकैः तम् खड्गचर्मणा सार्धम् ततः सोऽभून्महागजः करेण च महासिंहम् तम् च कर्षज गर्ज च कर्षतस्तु करम् देवी खड्गेन निरकृन्तत। ततो महासुरो भूयो माहिषम् वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यम् सचराचरम्। ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमम् पवौ पुनः पुनश्चैव जहासारुणलोचना ननर्दचासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्याम् च चिक्षेप चण्डिकाम् प्रतिबूदरान्। सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तम् मदोद्धूतमुखरागाकुलाक्षरम्। देव्युवाच गर्ज गर्ज क्षणम् मूढमधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तम् महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तस्तया निजमुखात्ततः अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्त्वा निपातितः। ततो हाहा कृतम् सर्वम् दैत्यसैन्यम् न नाशतत् प्रहर्षम् च परम् जग्मुः सकला देवता गणाः। तुष्टुवुस्ताम् सुरा देवीम् सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृदुश्चाप्सरो गणाः। कटाक्षैररिकुलभयदा मौलिबद्धे दुरेका शङ्खम् चक्रम् कृपाणम् त्रिशिकमपि करैरुद्वहन्तीम् त्रिनेत्रा सिंहस्कन्धाधिरूढा त्रिभुवनमखिलम् तेजसा पूरयन्ती ध्याये दुर्गाम् जयाख्याम् त्रिदश परिवृताम् सेविताम् सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादय सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या ताम् तुष्टुः प्रणति नम्रशिरोधराम् सा वाग्भिर्प्रहर्ष पुलकोद्गमचारुदेहाः। देव्यायया तदमिदम् जगदात्मशक्या निःशेष देवगण शक्तिसमूहमूर्त्या तामम्बिकाम् अखिल देव महर्षि पूज्या भक्त्या नता स्म विदधातु शुभानि सानः। यस्य प्रभावमतुलम् भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलम् बलम् च सा चण्डिकाखिल जगत्परिपालनाय नाशाय च अशुभभयस्य मतिम् करोतु। या श्री स्वयम्
सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां ज्ञता स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चादिवीर्यम् असुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्य सुरदेव गणादिकेषु हेतुः समस्त जगताम् त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदम् जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वमत एव जनैस्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिः हस्तसमस्तदोषैः विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलज्ञजुषां निधानम् उद्गीथरम्य पदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिल शास्त्रसारा दुर्गासि दुर्गभवसागर नौरसङ्गा श्रीकैडभारी हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशः सखासममलम् परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतम् प्रकृतमात्तरुषा तथापि वक्त्रम् विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितम् भ्रुकुटीकरालम् उद्यच्च शाङ्क सदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यतस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता
जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजवृत्त्यधारा येषां सदाभ्युदयदा भवति प्रसन्ना धन्याणि देवि सकलानि सदैव कर्माणि अत्यादृत प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्तै स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणि का त्वदन्या सर्वोपकार करणाय सदार्द्र चित्ता ये भिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहिता विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकर विस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेदत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतत् अविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्तम् केनोपमा भवतु ते अस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मद सुरारिभवं नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मान् तथा भुवं खड्गशूलगदादीनि
यानि चास्त्राणि तेम्बिके करपल्लव संगीनि तैरस्मान् रक्ष सर्वतः। ऋषिरुवाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगदां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैः दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान्। देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देवावूचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुः अस्माकं महिषासुरः यदि चापि वरो देयः त्वयास्माकं महेश्वरी। संस्मृता संस्मृता त्वं नो हिंसेधा परमापदः यश्चमर्त्यत् सवैरेभिः त्वां स्तोष्यति अमलानने तस्य वित्तर्धि विभवैः धनदारादि सम्पदाम् वृद्धये स्मत्प्रसन्ना त्वं भवेधा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैः जगदोर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मया ख्यातम् यथावत् कथयामि ते। शूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभा गौरीदेहसमुद्भवां त्रिजगतामाधारभूता महापूर्वामत्र सरस्वती मनुभजे शुम्भादि दैत्यार्दिनी। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृतामदबलाश्रयात् तावेव सूर्यतां तद्वत्
अधिकारं तथैन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रदुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः कृताधिकारास्त्रिदशाः ताभ्याम् सर्वे निराकृताः महासुराभ्याम् ताम् देवीम् संस्मरन्त्यपराजिताम् तयास्माकम् वरो दत्तो यथा पत्सु स्मृताखिलाः भवताम् नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिम् देव हिमवन्तम् नगेश्वरम् जग्मुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुवुः। देवावूचु नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मता रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रणताम् बुद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृताम् लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसंव्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
शांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दया रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टि रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृ रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। क्षितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमभीष्ट संशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभकेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धददैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन साब्रवीत्तान् सुरान् सुभ्रु भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्य समुद्भूता ब्रवीच्छिव स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्य पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददश्च चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलम् नैव तादृक् क्वचिद्रूपम् दृष्टम् केनचिदुत्तमम् ज्ञायताम् काप्यसौ देवी गृह्यताम् चासुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र ताम् भवान् द्रष्टुमर्हति
यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातरुश्चायं तथैवोच्चैः श्रवाहयः विमानं हंस संयुक्तम् एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् यदासिद्वेदसोद्भुतम् निधिरेष महापद्म समानीतो धनेश्वरात् किञ्जल्किनीं ददो चाब्धि मालाम् अम्लान पङ्कजाम् छत्रम् ते वारुणम् गेहे काञ्चनस्राभितिष्ठति तथायं स्यन्दनभरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वयाहृता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निश्चापि ददौ तुभ्यम् अग्निशौचे च वाससि एवम् दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वच शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतम् देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी ताम् ततप्राह श्लक्ष्णम् मधुरया गिरा दूत उवाच देवि दैत्येश्वर शुम्भ त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञ सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारि स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहम् सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान् अशेषतः तथैव गजरत्नम् च कृतम् देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतम् अश्वरत्नम् ममामरैः उच्चैश्रवससञ्ज्ञम् तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूताम् त्वाम् देवि लोके मन्यामहे वयम् सा त्वम् अस्मानुपागच्छ यतो रत्नभुजो वयम् माम् वा ममानुजम् वापि निशुम्भम् उरुविक्रमम् भज त्वम् चञ्चलापाङ्गि रत्नभूतासि वै यतः परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदम् धार्यते जगत् देव्युवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किम् त्वत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयताम् अल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो माम् जयति सङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः माम् जित्वा किम् चिरेणात्र पाणिम् गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवम् त्वम् देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेत् अग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवि किम् पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवा तस्तुर्येषाम् न संयुगे
शुम्भादीनाम् कथम् तेषाम् स्त्री प्रयास्यसि सम्मुखम्। सा त्वम् गच्छ मयैवोक्ता पार्श्वम् शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि। देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान्, किम् करोमि प्रतिज्ञामि यदनालोचिता पुरा। सत्त्वम् गच्छ मयोक्तम् ते यदेतत् सर्वमादृतः, तदा चक्ष्वासुरेन्द्राय स च युक्तम् करोतु तत्। नागाधीश्वर विष्टरा कर्णिपणोत्तम सोरु रत्नावली भास्वद्देहलताम दिवाकर निभाम नेत्रत्रयोद्भासिता माला कुंभकपाल नीरजकराम चंद्रार्ध चूडाम पराम सर्वज्ञेश्वर भैरवांक निलय पद्मावतीं चिंतये। कन्यवचो देव्याः सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुररात्ततः सक्रोधप्राह दैत्यानाम् अधिपम् धूम्रलोचनम्। हे धूम्रलोचनाशुत्वम् स्वसैन्य परिवारितः तामानय बलादुष्टा केशाकर्षण विह्वला तत्परित्राणद कश्चित् यदि गोत्तिष्ठते परः सहन्तव्यो मरोवापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्तदशीघ्रम् स दैत्यो धूम्रलोचनः मृतषष्ट्या सहस्राणाम् असुराणाम् द्रुतम् ययौ। स दृष्ट्वा ताम् ततो देवीम् तुहिनाचल संस्थिताम् जगादोच्चै प्रयाहीति मूलम् शुम्भनिशुम्भयोः। न चेत् प्रीत्याद्य भवति मद्मर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षण विह्वलाम्। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवम् तत किम् ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत् तामसुरो धूम्रलोचनः हुङ्कारेणैव तम् भस्म सा चकाराम्बिका ततः। अथ क्रुद्धम् महासैन्यम् असुराणाम् तथाम्बिकाम्
वर्षसायकैस्तीक्ष्णैः तथा शक्तिपरश्वधैः ततोऽधुतषटकोपात् कृत्वारादं सुभैरवं पपादासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यारास्येन चापरा आक्रम्य चाधरेणान्यान् स जघान महासुरान् केषाञ्चित् पाटयामास नखै कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठात् अन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनाधिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयितं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सहस्रमानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैः असुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिका ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्लाराबद्धमालां नियमितविलसत् चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालां ऋषिरुवाच आज्ञाप्तास्ते ततो दैत्याः चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेत ययुरभ्युद्यतायुधः ददृशुस्ते ततो देवीम् ईषद्दासां व्यवस्थिता सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः आकृष्टचापासिधराः तथान्ये तत्समीपगाः ततः कोपं चकारोच्चैः अम्बिका तानरीं प्रति कोपेन चास्या वदनम् मषीवर्णम् अभूत् तदा भ्रुकुटी कुटिला तस्य ललाटफलकादृतम् काली करालवदना
विनिष्क्रान्तासि पाशिनी विचित्र खड्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्कमांसादि भैरवा अतिविस्तार वदना जिह्वाललन भीषणा निमग्ना रक्तनयना नादा पूरित दिन्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयति तद्बलम् पार्ष्णिग्राहाम् कुशग्राहि योधखण्डा समल्भितान् समादायैकहस्तेन मुखे चिक्षेपवर्णान् तथैव योधम् तुरगैः रथम् सारथिना सह निक्षिप्य वक्त्रे दशनैः चर्वयम् त्यतिभैरवम् एकम् जग्राहकेशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यम् पुरसान्यम् अपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनाम् तद्बलम् सर्वम् असुराणाम् दुरात्मना ममर्दा भक्षयच्चान्यान् अन्यांश्चाताडयत्तथा असिनानि हता केचित् केचित् खड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलम् सर्वम् असुराणाम् निपातितम् दृष्ट्वा चण्डोऽभि दुद्राव ताम् कालीमतिभीषणा शरवर्षैर्महाभीमैः भीमाक्षीम् ताम् महासुरः छादयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभुव्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमम् भैरवनादी कालीकरालवक्त्रान्त दुर्दर्श दशनोज्ज्वला उत्थाय च महासिंहम् देवी चण्डमधावत् गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतम् रुषा हतशेषम् ततः सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राक प्रचण्डाट्टहासमिश्रम् अभ्येत्य चण्डिका मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयम् शुम्भम् निशुम्भम् च हरिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीम् कल्याणी
ललितम् चण्डिकावचः यस्मात् चण्डम् च मुण्डम् च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवि भविष्यसि। अरुणाम् करुणातरङ्गिताक्षीम् धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृताम् मयूखैः अहमित्येव विभावये भवानी। ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु शयितेषु असुरेश्वरः ततः कोपपराधीनचेता शुम्भप्रतापवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनाम् चतुरशीतिः निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणाम् कुलानि वै शतम् कुलानि धौराणाम् निर्गच्छन्तु ममाज्ञया। कालका दौर्हृदा मौर्याः कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः। आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम्। ततः सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका चोपबृंहयत्। धनुर्जा सिंह घण्टानाम् नादा पूरिददिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारिता नना। तम् निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः। एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषा भवायामरसिंहानाम् अतिवीर्यबलान्विताः। ब्रह्मेश गुह विष्णूना तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैः चण्डिकाम् ययुः। यस्य देवस्य यद्रूपम् यथा भूषणवाहनम् तद्वदेवहितच्छक्तिः असुरान् योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिः ब्रह्माणि साभिधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा। कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यान् अम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिः गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ग खड्गहस्ताभ्युपाययौ। यज्ञवाराहमतुलम् रूपम् व्याभिव्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीम् बिभ्रती तनु।
नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तरणक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रम् मम प्रीत्याह चण्डिका ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलम् ईशानमपराजिता धूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भनि शुम्भयोः ब्रूहि शुम्भम् निशुम्भम् च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवा सन्तु हविर्भुजः यूयम् प्रयात पातालम् यदि जीवितुमिच्छथ बलावले पादद चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवापिशिते नवः यतो नियुक्तो दौत्येन तया देव्या शिव स्वयम् शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातम् महासुराः आमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुद्धतामर्षास्ताम् देवीममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयाध्मात् धनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपादविदारितान् खड्वाङ्गपोथितां स्टारी कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौ जसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्री कुलिशपातेन शतशो दैत्यदानवाः ते दुर्विदारिता पृथ्व्याम् रुधिरौघ प्रवर्षिणः तुण्ड प्रहार विध्वस्ता दंष्ट्राग्रछद वक्षसः वाराह मूर्त्या न्यपतन् चक्रेण च विदारिताः नखैर्विदारितांश्चान्यात् भक्षयन्ती महासुरान् नारसिंही च चाराजौ नादा पूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतु पृथिव्याम् पतिताम् स्तान् चकादाथ सा तदा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैः नेषुर्देवारिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योधुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः स
समुत्पतति मेदिन्याम् तत्प्रमाणस्तदा सुरः युयुधे स गदा पाणिः इन्द्रशक्त्या महासुरः ततश्चैन्द्रे स्ववज्रेण रक्तबीजमताडयत् कुलिशेलाह तस्याशु बहुशुस्रावशोणितम् समुत्तस्तु ततो योद्धाः तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जाताः तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समम् मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तम् पुरुषाः ततो जाता सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघः तेनासञ्चतशोऽसुराः तैश्चासुरा सृक्सम्भूतैः असुरैः सकलम् जगत् व्याप्तमासीत् ततो देव भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच काली चामुण्डे विस्तीर्णम् वदनम् कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रदिच्छत्वम् वक्त्रेणानेन वेगिता भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजगानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वा जगानाथ गदया तत्र चण्डिकाम् न चास्या वेदनाम् चक्रे गदा पातो अल्पिकामपि तस्याः तस्य देहात्तु बहु शुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येस्य रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः जघान रक्तबीजम् तम् चामुण्डापीतशोणितम् सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप तेषाम् मातृगणो जातो ननर्ता शृङ्मदोद्धतः